तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां
पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम् तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम् तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम् तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम् तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम् तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम् तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम् तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम् तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्
तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्। तप्तकाञ्चनसङ्काशां कनकाभरणान्वितां हेमताटङ्कसंयुक्तां कस्तूरीतिलकान्वितां हेमचिन्ताकसंयुक्तां पूर्णचन्द्रमुखाम्बुजां पीताम्बरसमोपेतां पुष्पमाल्यविभूषितां मुक्ताहारसमोपेतां मुकुटेन विराजितां महावज्रेश्वरीं वन्दे सर्वैश्वर्यफलप्रदाम्।